नमस्कार मित्राणि, शुभसन्ध्या। पूर्वमपि वयं बहुवारं संस्कृतभाषामनोविज्ञानं पुनश्च शिक्षणपद्धतिसम्बन्धीयप्रश्नान् आलोचनां कृतवन्तः। अद्यापि यान् प्रश्नान् अहम् अत्र आलोचनां करोमि। कियत् दिवसात् पूर्वमपि तान् प्रश्नानाम् आलोचनां कृतवान् आसम्। तथापि अद्य परीक्षादृष्ट्या यतोहि ते प्रश्नाः अत्यन्तं महत्त्वपूर्णाः सन्ति, पुनरपि केचन नूतनाः सन्ति ये खलु तेषां प्रश्नानामपि अभ्यासं न कृतवन्तः। अतः तेषां कृते एव सत्रमिदम् अस्ति। अद्य पुनः वयं संस्कृतभाषामनोविज्ञानं पुनश्च शिक्षणपद्धतिसम्पर्क्य केचन प्रश्नान् अत्र अभ्यासं कुर्मः। केचन नूतनाः प्रश्नाः सन्ति, केचन पुरातनप्रश्नाः, यतोहि ते प्रश्नाः परीक्षा उपयोगिनः सन्ति, अतः अपि ते प्रश्नाः अत्यन्त उपयोगी भवन्ति। आरम्भं कुर्मः। ये खलु नूतनाः अत्र सन्ति ते निश्चयेन अत्र टेलिग्राम् मध्ये प्रविशन्ति, तथा भवन्तः PDF आदिकं प्राप्स्यन्ति। संस्कृत मीडियम् इति इन्स्टाग्राम् मध्ये अपि प्रविशन्ति, तथा भवन्तः संस्कृतनियुक्तिसम्पर्कीयसूचना अपि प्राप्स्यन्ति एव। आरम्भं कुर्मः एव। प्रथमः प्रश्नः अस्ति, पठनकौशलस्य विधिः वर्तते। पठनकौशलं तु जानन्ति एव, अस्माकं भाषाशिक्षणे 4 कौशलानि सन्ति। प्रारम्भिकसमये भवति श्रवणं, द्वितीयं भवति भाषणं, तृतीयं भवति पठनं, चतुर्थम् अथवा अन्तिमं भवति लेखनम् इति। अतः तृतीयकौशलं पठनकौशलस्य विधिः एतेषु का अस्ति? अक्षरविधिः, शैक्षिकभ्रमणविधिः, कथनविधिः, अभिव्यक्तिविधिः। पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति। प्रायः सर्वे जानन्ति एतस्य उत्तरमपि अक्षरविधिः इति। अक्षरविधिः एव अत्र सम्यक् उत्तरं भवति। पठनकौशलस्य विकासार्थं तत्रापि विभागीकरणं भवति। यथा प्रारम्भिकसमये वर्णलेखनस्य आवश्यकता भवति। वर्णलेखनं प्रारम्भिकसमये आवश्यकं भवति। अत्र सम्यक् रूपेण अत्र स्क्रीन् मध्ये लेखनं न भवति। प्रारम्भिकसमये वर्णलेखनं चलति। परवर्तिसमये वर्णलेखनात् परं द्वितीयम् आगच्छति एव अक्षरं। वर्ण अक्षर प्रायः समानमेव अस्ति एव। परवर्तिसमये शब्दः आगच्छति, पुनश्च वाक्यं प्रति गच्छति। इत्युक्ते सोपानत्रयं भवति। प्रारम्भिकसमये वर्ण अथवा अक्षरः, द्वितीयं शब्दं प्रति आगच्छति, तृतीयं वाक्यं प्रति गच्छति, तदनन्तरं स पुस्तकपठनं करोति। अतः वक्तुं शक्नुमः अत्र पठनकौशलस्य विधिः एतेषु का भवति? अक्षरविधिः इति। कुत्रचित् तदपि वर्णविधिः नाम्ना प्रसिद्धं भवति। अतः सम्यक् उत्तरं भवति अक्षरविधिः इति। परवर्ती प्रश्नं पश्यामः। द्वितीयं प्रश्नं, प्रस्तावना, विषय उपस्थापनं, तुलना, सामान्यीकरणं, प्रयोगम्। एषा पञ्चपदी केन प्रस्तुतः? केन प्रस्तुता इति भवेत् अत्र। प्रस्तावना, पुनश्च विषयस्य उपस्थापनं, तृतीयं तुलना, चतुर्थं सामान्यीकरणं, पञ्चमं प्रयोगः। एतत् पञ्चपद्धति केन प्रस्तुतः, केन प्रस्तुतं कृतम् इति प्रश्नं करोति एव। BP वकील् महोदयः, हर्वटीय महोदय, वाल्टन् महोदय, न केनापि। प्रायः एतस्य उत्तरं जानन्ति, अतः अहम् अत्र चर्चाम् अधिकं न करोमि। अत्र सम्यक् उत्तरं भवति हर्वटीयपञ्चपद्धतिः एव भवति एतद्। तस्य नाम्ना एव प्रसिद्धम् अस्ति हर्वटीयपञ्चपद्धतिः। इदानीं हर्वटीयपञ्चपद्धतिः समयाभावात् अपि शिक्षाक्षेत्रे प्रचलितं न भवति। तस्य स्थाने पद्धतित्रयं चलति। इत्युक्ते प्रारम्भिकसमये भवति प्रस्तावना, तदनन्तरं विषय उपस्थापनम्, अनन्तरं साक्षादेव प्रयोगः। एतत् पद्धतित्रयम् इदानीं प्रायः शिक्षाक्षेत्रे एव चलति एव। प्रस्तावना, विषयस्य उपस्थापनं, विषय उपस्थापनं सर्वे आगच्छन्ति। तत्र प्रश्नाः आगच्छन्ति, तत्र श्रेणीकार्यम् आगच्छति, सर्वम् आगच्छति तत्र। अनन्तरम् अस्ति पुनश्च आगच्छति एव मूल्याङ्कनं, तदेव अस्ति। अतः सम्यक् उत्तरं भवति एव हर्वटीयपञ्चपद्धतिः इति। अग्रे गच्छामः परवर्ती प्रश्नं प्रति। यस्मिन् काव्यविधे शिक्षकः पूर्वं शब्दानां व्याख्यां करोति, ततः परं श्लोकस्य अर्थं कथयति, सा विधि केन नाम्ना कथितः? दण्डान्वय, खण्डान्वय, व्याख्या, गीतविधिः। समीचीनम् उत्तरम् अत्र किं भवितुमर्हन्ति? भवन्तः अपि वक्तुं शक्नुवन्ति एव। या विधिः अस्ति तस्यां विध्यां किं भवति? प्रारम्भिकसमये शिक्षकः शब्दानां व्याख्यां करोति, ततः परं पुनश्च किं करोति? श्लोकस्य अर्थं वदति। परवर्तिसमये अन्तिमक्षणे पुनश्च श्लोकस्य अर्थकथनात् परं पुनश्च मूल्याङ्कनम् इत्यादिकं करोति। अत्र प्रश्नं करोति, प्रारम्भिकसमये किं करोति? शब्दानां व्याख्यां करोति, तदनन्तरं श्लोकस्य अर्थं कथयति। एषा का विधिः? अत्र पश्यामः चेत् समीचीनम् उत्तरं भवति दण्डान्वयविधिः इति। दण्डान्वय, खण्डान्वय एतयोः यदि वयं पश्यामः चेत् जनकः भवति। परवर्ती प्रश्नं पश्यामः। चतुर्थप्रश्नः भवति, आचार्यभरतानुसारं नाटकमञ्चनस्य शिक्षणस्य च प्रमुख उद्देश्यम् अस्ति।
नाट्यशास्त्रस्य एव रचनाकारः भवति आचार्य भरतमुनिः एव। तस्य मतानुसारं नाटकमञ्चनस्य अथवा नाटकशिक्षणस्य किम् उद्देश्यं? विनोदजननं, हितोपदेशजननं, विश्रान्तिजननम्, एतानि सर्वाणि। सम्यक् विकल्पमेव, अत्यन्तसरलः प्रश्नः भवति एव, अत्यन्तं नाम अत्र समीचीनम् उत्तरं भवति। एतानि सर्वाणि वयं यदि नाटकं पाठयामः चेत् एतत् सर्वमेव अस्माकं लक्ष्यं भवति, यत् आनन्दप्राप्तिः भवतु, हितोपदेशमपि जनाः प्राप्नुवन्तु, पुनश्च यद् मनसि यद् समस्या भवति, समस्या इत्युक्ते मन यद् भाराक्रान्तः भवति तदपि गच्छतु। अतः एतत् सर्वमेव लक्ष्यं भवति एव, विनोदजननं, हितोपदेशप्राप्ति, पुनश्च विश्रान्तिजननम्, एतत् सर्वमेव तत्र मूललक्ष्यं भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। व्याकरण अनुवादविधिः यस्मिन् विधे स्थूलात् सूक्ष्मं प्रति, सरलात् कठिनं प्रति, ज्ञानात् अज्ञानं प्रति, ज्ञातात् अज्ञातं प्रति, मनोविज्ञानात् विज्ञानं प्रति इत्यादीनां वैज्ञानिकनियमानां परिपालनं भवति। एषा विधिः केन नाम्ना प्रसिद्धा? भण्डारकरविधिः, निर्बाधविधिः, सरलविधिः, व्याख्यानविधिः। अत्र सामान्यरूपेण पश्यति चेत् प्रश्नं पृच्छति व्याकरण अनुवादविधेः अपरनाम किम् इति। अत्र वक्तुं शक्नुमः एव, सम्यक् उत्तरम् अत्र भवति भण्डारकरविधिः इति। सम्यक् विकल्पः भवति भण्डारकरविधिः। यस्यां पद्धत्यां किं भवति, एवं प्रकारेण नियमः प्रचलति एव। भण्डारकरविधेः एव आरम्भः भवति एव डॉक्टर रामकिशन् भण्डारकरः। यद्यपि एतस्य आरम्भः प्रारम्भिकसमये विदेशे भवति, तथापि एतस्य प्रारम्भः 1857 वर्षे एव, यदा मेकल् शिक्षायाः आरम्भः भवति भारते। तस्मिन् समये भारते ट्रान्स्लेशन् मेथड् इत्युक्ते व्याकरण अनुवादपद्धत्याः एव आरम्भः भवति। परवर्ती समये एतद् बहु प्रसिद्धं भवति, भारते अपि एतस्य प्रचलनं भवति। मूललक्ष्यम् आसीत् आङ्ग्लजनानां संस्कृते यद् ज्ञानम् अस्ति तद् ज्ञानं प्राप्तुं ते इच्छुकाः आसन्। अतः संस्कृतात् आङ्ग्लभाषां प्रति अनुवादः, पुनश्च आङ्ग्लभाषातः संस्कृतं, सरलसंस्कृतं प्रति अनुवादः तेषां मूललक्ष्यम् आसीत्। किन्तु पद्धत्याः सुप्रयोगः न अभवत्। दीर्घ 100 वर्षमेव एतस्य पद्धत्याः प्रयोगः भारते सम्पूर्णरूपेण अभवत् एव, अत्र संशयः न आसीत्। किन्तु दुःखस्य विषयः, एतस्य सम्यक् रूपेण न कोऽपि नाम प्रयोगः शिक्षाक्षेत्रे अकुर्वन्, यस्मात् कारणात् एव एतादृशी स्थितिः एव परवर्ती समये आगच्छति एव। अन्यथा एतस्य मूललक्ष्यम् आसीत् संस्कृते यद् ज्ञानम् अस्ति तस्य ज्ञानस्य एव अनुवादम् आङ्ग्लभाषया भवतु, आङ्ग्लभाषातः एव पुनश्च अनुवादं सरलसंस्कृतं प्रति भवतु इति। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। यदि शिक्षकः शिक्षणेन सह समवेगात्मक उष्णताम् अपि प्रतिपादयति, तदा तस्य शिक्षणं भवति मन्दं, त्वरितं, सामान्यं, प्रभावी। समीचीनं विकल्पम् अत्र पश्यामः चेत्, अत्र यदि वयं पाठनकाले मध्ये मध्ये यदि किमपि छात्रान् उत्साहवर्धनार्थम् एका कथां वदामः अथवा लघु लघु हास्यकणिका वदामः, तेन अस्माकं शिक्षा किं भवति, प्रभावी भवति। केवलं वयं कक्षां प्रति गच्छामः, तत्र गत्वा एव एकहोरा अस्ति, तत्र एकं केवलं पाठयित्वा आगच्छामः, एक्टिविटि इत्यादिकं न कुर्मः चेत् तेन अस्माकं कक्षा कदापि सक्रिया न भवति। यदि कक्षां सक्रियताम् आनेतुम् इच्छन्ति, कक्षायां यदि सक्रियताम् आनेतुम् इच्छन्ति, तदर्थं किं करणीयं, मध्ये मध्ये उष्णता किञ्चित् दातव्यम्। इत्युक्ते मध्ये मध्ये हास्यकणिका वक्तव्या, पुनश्च विविधाः विकल्पाः सन्ति तत्रैव, कथा इत्यादिकं वक्तुमपि शक्नुमः, तत् सर्वं तत्र भवितुम् अर्हति एव। परवर्ती प्रश्नं प्रति गच्छामः। अत्र सम्यक् विकल्पः भवति प्रभावी भवति इति। भाषाकौशलं सम्पादनाय साधनं विद्यते। भाषाकौशलम् अस्ति, 4 भाषाकौशलानि सन्ति। तेषां साधनं किम् अस्ति? कथाश्रवणं, पदक्रीडा, अभ्यास, पठनं। भाषाकौशलं सम्पादनार्थम् एकं साधनं किम् अस्ति एतेषु? कथाश्रवणं, पदक्रीडा, अभ्यास, पठनं। पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति अभ्यासः इति। भाषाकौशलं सम्पादनार्थम् एकं साधनं भवति अभ्यासः। यदि वयम् अधिकम् अभ्यासं कुर्मः, अस्माकं भाषादक्षता तथा वृद्धिः भवति। यदि प्रतिदिनं किञ्चित् भवन्तः वदन्ति अथवा लिखन्ति अथवा पठन्ति, तेन भवतः बहु लाभः भवति। अतः भाषाकौशलानां सम्पादनार्थं यदि साधनं किमपि अस्ति तद्भवति एव अभ्यासः इति। परवर्ती प्रश्नं प्रति गच्छामः। पद्यशिक्षणस्य कस्मिन् विधि प्रश्नः व्याकरणसम्बन्धिताः भवन्ति? वयं पद्यं पाठयामः, पद्यपाठनार्थं विविधाः विधयः सन्ति, किन्तु प्रसिद्धविधिद्वयं खण्डान्वयविधिः, दण्डान्वयविधिः। यद्यपि मनोवैज्ञानिकविधिः भवति खण्डान्वयविधिः, तथापि शिक्षादानक्षेत्रे भवन्तः अधिकाधिकं द्रष्टुं पारयन्ति दण्डान्वयविधिः एव प्रयोगो भवति एव। अहमपि पाठयामि, तत्रापि अहं दण्डान्वयविधिद्वारा एव पाठयामि एव।
दण्डान्वयविधेः परम् अन्तिमक्षणे एव खण्डान्वयविधि अनुसारम् एकद्वयं प्रश्नं भवति एव। अस्तु, अत्र प्रश्नं करोति पद्यशिक्षणार्थं ये खलु विधयः सन्ति तेषु विधिषु कस्मिन् विधे कस्यायां विधाय कस्मिन् विधे प्रश्नः व्याकरणसम्बन्धितः भवन्ति। खण्डान्वय, दण्डान्वय, भाषाविधि, तुलनाविधि। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव अत्र उत्तरं सम्यक् भवति। खण्डान्वयविधि, खण्डान्वयविधि मध्ये किं भवति, प्रश्नः साक्षात् अत्र एकं श्लोकं वदामि। मेघदूतस्य अस्ति एव श्लोकं, प्रथममङ्गलाचरणमेव अस्ति। कश्चित् कान्ता विरह गुरुणा स्वाधिकारात् प्रमर्त। अत्र एवं प्रकारेण एका पङ्क्तिः अस्ति इति चिन्तयन्तु। अत्र प्रश्नः आगच्छति, कश्चित् कान्ता यक्षः कुतः विरहयुक्ता आसीत्। एवं प्रकारेण लघु लघु प्रश्नः अपि भवितुं तत्रापि अर्हति एव। अतः वयं तत्र खण्डान्वयविधिमध्ये एवं लघु लघु प्रश्नाः भवन्ति क्रियापदं स्वीकृत्य, किन्तु दण्डान्वयपद्धतिमध्ये तदेव सम्पूर्णगद्यरूपेण वक्तव्यं भवति। अस्तु, अत्र किञ्चित् अग्रे पद्धतीनां विषये एकं नूतनं प्रश्नपत्रम् आगच्छति। यत् खलु OSSC, यत् इदानीं वयं जानीमः SSC एव एक्साम् कण्डक्ट् करोति, तत्र OSSC मध्ये कीदृशाः प्रश्नाः भविष्यन्ति, तादृशान् प्रश्नान् वयम् इदानीं प्रस्तुतं कुर्मः। अग्रिमसप्ताहे तस्य प्रश्नपत्रस्य आगमनं भविष्यति। तस्मिन् समये वयं तेषां प्रश्नानां विषये चर्चाम् अधिकाधिकं कुर्मः। तावत्पर्यन्तम् एतत् किञ्चित् सामान्यरूपेण आलोचनां कुर्मः एव। सामाजिकदृष्टिकोणो शिक्षायाः प्रमुखम् उद्देश्यं किं वर्तते। सामाजिकदृष्टि अनुसारं शिक्षायाः मुख्य उद्देश्यं किम् अस्ति। धनार्जनं, व्यावसायिकशिक्षाप्रदानम्, अवकाशस्य सदुपयोगम् अथवा मानवस्य सर्वाङ्गीणविकासः। वयं छात्रान् किमर्थं पाठयामः इत्युक्ते धन उपार्जनं करोतु लक्ष्यमस्ति एव। यदि धनं न उपार्जयति चेत् कः लाभः। व्यावसायिकशिक्षाप्रदानं, एतादृशमेकं कलाम् अथवा ज्ञानं प्राप्नोतु येन सः अग्रे गत्वापि तस्य सदुपयोगं करिष्यति। अतः एतदपि आवश्यकमस्ति। एतत्तु न पाठयामि यत् समयस्य सदुपयोगं सः करोतु अथवा अवकाशस्य सदुपयोगं करिष्यति, तदर्थं तु वयं न पाठयामः। अतः अयं विकल्पः तु कदापि न भवितुम् अर्हति। तथापि एतेषु चतुर्षु विकल्पेषु यदि पश्यामः चेत् सर्व उत्कृष्ट विकल्पः भवति मानवस्य सर्वाङ्गीणविकासः। अस्माकं मूललक्ष्यं भवति मानवस्य सर्वाङ्गीणविकासः भवति चेत् वयं छात्रस्य अथवा तस्य बालकस्य बहु किमपि लाभः भवति। अतः अत्र सम्यक् विकल्पः अस्ति। मानवस्य सर्वाङ्गीणविकासः अस्ति एव शिक्षायाः प्रमुख उद्देश्यं। परवर्ती प्रश्नं प्रति गच्छामः। कण्ठस्था तु या विद्या कस्य शिक्षणपद्धत्या मूलस्रोतः अस्ति। कण्ठस्था तु या विद्या, कण्ठस्थविद्या कस्य शिक्षणपद्धत्याः मूलस्रोतः अस्ति। पाठ्यपुस्तकपद्धते, प्रत्यक्षपद्धते, पाठशालापद्धति, समन्वयपद्धति। अत्र प्रश्नं करोति कण्ठस्थ एकां विद्यां कण्ठस्थं कस्यां पद्धत्यां भवति। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र चत्वारः विकल्पाः अपि सन्ति एव। कण्ठस्था या विद्या कस्य पद्धत्याः एव मूलस्रोतः अस्ति। अत्र पश्यामः चेत् समीचीनम् उत्तरम् अत्र भवति पाठशालापद्धतिः। पाठशालापद्धतिः किम् आसीत्, प्राचीनकाले आसीत् एव पाठशालापद्धतिः। गुरुकुलपरम्परा इति अवगच्छतु एव। गुरुकुलेषु इदानीमपि पश्यन्तु तत्र कण्ठस्थीकरणमेव तत्र मुख्यं लक्ष्यं भवति, न तु केवलं तत्र चिन्तनं स्मरणम्। एतत् द्वितीयं विकल्पं भवति। यतोहि वेदमन्त्राणां यदि कण्ठस्थीकरणं न भवति तर्हि सः छात्रः अग्रे गत्वा तस्य मन्त्रस्य उच्चारणं कर्तुं न शक्नोति। अर्थम् अवगच्छति चेत् सः कदाचित् तस्य कुत्रचित् गत्वा तस्य महत्त्वं बोधयितुं शक्नोति। किन्तु यदि मन्त्राणां सः कण्ठस्थं न करोति चेत् तस्य कृते बहु समस्या भवति। अतः पाठशालापद्धत्याः प्रमुखं लक्ष्यम् आसीत् एव कण्ठस्थीकरणम् इति। अत्र प्रमुखं लक्ष्यं किम् आसीत्, कण्ठस्थीकरणं। परवर्ती प्रश्नं प्रति गच्छामः। अधोक्ताः विधयः काठिन्यनिवारणविधिः इति नाम्ना प्रसिद्धः। अधो ये खलु विधयः सन्ति तेषु का विधिः काठिन्यनिवारणनिमित्तम् एका उत्कृष्टविधिः इति पृच्छति एव, अथवा काठिन्यनिवारणनिमित्तम् एका विधिः वर्तते। उद्बोधनविधिः, प्रवचनविधिः, स्पष्टीकरणविधिः, एते त्रयः। पश्यामः चेत् अत्र समीचीनम् उत्तरं किं भवितुम् अर्हति। काठिन्यनिवारणनिमित्तम् एते त्रयः एव सन्ति एव। उद्बोधनं दत्वा अपि वयं छात्राणाम् एव काठिन्यनिवारणं कर्तुं शक्नुमः, अत्र संशयः नास्ति। प्रवचन इत्युक्ते तस्य महत्त्वादिकं बोधयित्वा कथामाध्यमेन अपि तस्य समाधानं कर्तुं शक्नुमः, अत्रापि संशयः नास्ति। स्पष्टीकरणरूपेण अपि वयं स्पष्टीकरणं कृत्वा अपि विषयस्पष्टीकरणं यत् कुर्मः तेन अपि वयं छात्रस्य काठिन्यनिवारणं कर्तुमपि शक्नुमः। अतः सम्यक् विकल्पः अत्र भवति एते त्रयः।
काठिन्यनिवारणे तु भिन्नभिन्नविधयः सन्ति। प्रत्यक्षविधिद्वारा करोति चेत् तत्र उपकरणानि स्वीकरोति, कथाद्वारा अपि काठिन्यनिवारणं कर्तुम् अर्हति, भिन्नभिन्नविधयः सन्ति। अतः अत्र सम्यक् विकल्पः भवति एते त्रयः इति। परवर्ति प्रश्नं प्रति गच्छामः। उच्चारणशिक्षणे अनुवाचन प्रश्नोत्तर काठिन्यनिवारण आदीनां च सोपानावसरे शिक्षकेन का विधि अनुसरणीयः? प्रश्नोत्तरविधि, व्यवहारविधि, अनुकरणविधि, परिष्कारविधि, चत्वारः विकल्पाः सन्ति। समीचीनम् उत्तरं किं भवति वक्तुं शक्नुवन्ति एव। किं भवितुमर्हति अत्र? प्रश्नोत्तर, व्यवहार, अनुकरण, परिष्कार। पश्यामः चेत् अत्र समीचीनविकल्पः भवति परिष्कारविधिः इति। परिष्कारविधिद्वारा वयं छात्राणां वाचने अथवा वाचने यत्र कुत्रापि काठिन्यं छात्रम् अनुभवति तस्य निवारणं कर्तुं शक्नुमः। यथा पश्यन्तु, वाचनं मुख्यतः त्रिविधं भवति। एकमस्ति आदर्शवाचनं, यत् खलु शिक्षकः करोति। आदर्शवाचनं शिक्षकस्य कार्यं भवति। अत्र स्क्रीन् मध्ये सम्यक् लेखनं न भवति, अतः लेखितुमपि अहं न पारयामि। द्वितीयमस्ति आदर्शवाचनात् परम् अनुवाचनम्। अनुवाचनस्य कार्यं करोति एव केवलं छात्रः करोति तत्र अनुवाचनं। तृतीयं कार्यं भवति अनुवाचनात् परं मौनवाचनं। मौनवाचनमपि तत्र छात्रस्य एव तत् कार्यं केवलं भवति। अतः वाचनत्रयं भवति, आदर्शवाचनम्, अनुवाचनं, मौनवाचनम् इति। अस्तु, अत्र वाचनानां काठिन्यनिवारणं कुत्र भवति? प्रश्नोत्तरविधिद्वारा कर्तुं न शक्नुमः। व्यवहारद्वारा अपि वयं तत्र नाम किं तेषां काठिन्यनिवारणमपि भवितुं न अर्हति। अनुकरणद्वारा, अनुकरण इत्यपि बहूनां मतं भवति, किन्तु अनुकरणद्वारा अपि वयं छात्राणां काठिन्यनिवारणस्य समाधानं कर्तुं न शक्नुमः। अनुकरणं यदि शिक्षकं त्रुटिः करोति चेत् छात्राणामपि त्रुटिः भवति। अनुकरणं करोति यतो हि समाजात् अनुकरणं करोति यतः छात्रस्य अपि तत्र त्रुटिः भवति। अतः परिष्कारविधिद्वारा वयं छात्राणां वाचनसमये यत्र कुत्रापि कठिनतम् अनुभवति तत्र वयं समाधानं कर्तुं शक्नुमः। परिष्कार इत्येव अत्र उल्लिखितः एव अस्ति एव, अतः संशयः नास्ति एव। परवर्ती प्रश्नः अस्ति। पाठ्यपुस्तकस्य प्रारम्भाय छात्राणां पूर्वज्ञानस्य आधारिताः प्रश्नाः कथ्यन्ते। पाठ्यपुस्तकस्य यदा आरम्भः भवति तस्मिन् समये छात्राणां पूर्वज्ञानस्य आधारिताः प्रश्नाः कथ्यन्ते। कस्मिन् सोपाने? प्रस्तावना, आवृत्ति, निदान, बोधात्मक। पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति। विषयप्रारम्भात् पूर्वं छात्राणां कृते किं भवति नाम प्रस्तावना इति कौशलं भवति। प्रस्तावनामध्ये एव तत्र पूर्वप्रश्नस्य अथवा पूर्वविषयात् एव प्रश्नः नाम शिक्षकः पृच्छति एव। आवृत्त्यात्मक इत्युक्ते विषयस्य पाठनं यदा समाप्तं भवति अथवा मध्ये मध्ये अपि आवृत्त्यात्मकप्रश्नः भवति एव। निदानात्मकप्रश्नः यदि विषयः कष्टदायकमस्ति तस्य विषयस्य कष्टतां दूरीकर्तुं सः तत्र शिक्षकः छात्राः निदानात्मकप्रश्नं पृच्छति। बोधात्मकप्रश्नः विषयपाठनात् परं छात्रस्य विषयः कियत् अवबोधः अभवत् तदर्थमेव बोधात्मकप्रश्नः भवति। अतः सम्यक् विकल्पः अस्ति अत्र प्रस्तावनात्मकप्रश्नः इति। परवर्ती प्रश्नः अस्ति। भाषाशिक्षणकौशलेषु अन्तिमं कौशलम् अस्ति। बहु सरलः प्रश्नः अस्ति। पुनश्च अयं प्रश्नः 2022 CST मध्ये अपि आसीत् एव। CST मध्ये अपि आसीत्। भाषाशिक्षणकौशलेषु अन्तिमं कौशलमस्ति। पश्यामः चेत् तत्र समीचीनम् उत्तरं भवति लेखनम् इति। अत्र संशयः न भवेत् एव सर्वेषां। सर्वे अवगच्छन्तु, कस्यापि संशयः न भवेत्। भाषाशिक्षणकौशलेषु अन्तिमं कौशलं किम् अस्ति? लेखनम् इति। परवर्ती प्रश्नः अस्ति। व्याकरणशिक्षणविधिषु एषा विधिः न परिगण्यते। यदा वयं व्याकरणं पाठयामः तस्मिन् समये एका विधिः अस्ति यस्य विधेः प्रयोगः न भवति। अभिनय, आगमन, निगमन, आरोह। पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति एव। आगमन आरोह समानः अस्ति एव, अत्र संशयः न भवेत् कस्यचित्। अयं विधिः नाम पर्यायवाची एव अस्ति एव। आगमन अस्ति, आरोह अस्ति, समानः अस्ति एव, अत्र संशयः न भवेत्। निगमनविधिः एतस्य अन्येकं नाम भवति अवरोहपद्धतिः इति। अथवा निगमनविधिः अस्ति तस्य अन्यनाम अस्ति अवरोधपद्धतिः इति। आरोहपद्धत्याः अन्यनाम अस्ति आगमनविधिः, तद्वदेव निगमनविधेः अन्यनाम अस्ति एव अवरोहविधिः अथवा अवरोहपद्धतिः। अभिनयविधिः व्याकरणशिक्षादानक्षेत्रे आवश्यकं न भवति। साहित्यशिक्षादाने अथवा नाटकशिक्षादानसमये एव अभिनयविधेः आवश्यकता भवति एव। अतः सम्यक् विकल्पः अत्र किम् अस्ति? अभिनयविधिः इति सम्यक् उत्तरं भवति। यतोहि अभिनयविधिद्वारा वयं व्याकरणं न पाठयामः। परवर्ती प्रश्नः अस्ति। अध्यापकेन काव्यमयं वातावरणं कस्याः पाठयोजनायां स्रोष्टान्यम् इत्युक्ते वक्तव्यं। कस्यां पाठयोजनायां वक्तव्यमेव। व्याकरणपाठयोजनायां, नाटकपाठयोजनायां, पद्यपाठयोजनायां, गद्यपाठयोजनायां। कां विषयं पाठनसमये गद्य अथवा पद्य अथवा नाटके तेषु किं पाठनसमये शिक्षकः काव्यमय वातावरणं निर्माणं कर्तुम् इच्छति एव। सम्यक् उत्तरं भवति
पद्यपाठयोजनसमये पद्यं यदा वयं पाठयामः तस्मिन् समये वयं प्रयासं कुर्मः अस्माकं कक्षा अपि काव्यमयं भवतु। परवर्ती प्रश्नं पश्यन्तु। विचारसम्प्रेषणस्य प्रभावी माध्यमम् अस्ति। विचारसम्प्रेषणार्थं प्रभावी इत्युक्ते उत्तममाध्यमः कः अस्ति? अभिव्यक्ति, शैली, कौशलं, भाषा। पश्यामः चेत् उत्तमं विकल्पः अस्ति भाषणं, क्षम्यते भाषा इति। भाषाद्वारा वयम् अस्माकं मनसि यत् चिन्तनम् अस्ति अथवा विचारः अस्ति तत् प्रकटयितुं शक्नुमः एव। अहं मम भाषाद्वारा एव मम मनसि यत् किमपि आगच्छति तत् प्रकाशनं करोमि। अतः सम्यक् विकल्पः अत्र किं भवति? भाषा इति। विचारसम्प्रेषणार्थं प्रभावी माध्यमः भवति भाषा एव, अत्र संशयः न भवेत्। परवर्ती प्रश्नं प्रति गच्छामः। सामान्यतः अनुवादस्य कति भेदाः सन्ति? अयमपि कश्चन अत्यन्तं महत्त्वपूर्णः प्रश्नः अस्ति, यतोहि एतस्य प्रश्नस्य एव छात्राः बहुवारमपि अशुद्धतां कुर्वन्ति, भिन्नभिन्नपि एतस्य उत्तराणि अपि भवन्ति एव। बहूनामपि अत्र संशयः भवति, एतस्य उत्तरं भिन्नभिन्नपुस्तकेषु भिन्नभिन्नरूपेण भवति। विकल्पान् पश्यन्तु, 4, 3, 5, 7 एवं प्रकारेण भिन्नभिन्नविकल्पाः सन्ति। अत्र सम्यक् विकल्पः किं भवितुम् अर्हति? बहूनां संशयः भवति। अतः तदर्थमपि अहम् एकम् अनुवादविषये अपि एकं स्वतन्त्रं वीडियोमपि निर्मितवान्, ऐ बटन् मध्ये उपलभ्यते, गत्वा द्रष्टुम् अर्हन्ति एव। अतः अत्र उत्तरमपि भिन्नम् आगच्छति। कुत्रचित् जनाः 3 इति वदन्ति, कुत्रचित् 4 इति वदन्ति। अतः एतस्य सम्यक् उत्तरं किं भवति तद् वीडियो मध्ये भवन्तः द्रष्टुं शक्नुवन्ति। अत्रापि अहं विकल्पद्वयमेव भवतां सम्मुखे स्थापयामि। एकं 3 इति भवन्तः चेतुम् अर्हन्ति। अन्यमेकम् अस्ति, किम् अस्ति? 4 इत्यपि बहुषु पुस्तकेषु अस्ति, यथा मातृभाषाविधि, पुनश्च पुस्तकविधि, दुभाषीयविधि, तुलना अनुवादविधि, एवं प्रकारेण एकं विधि भवति। अन्यमेकं भवति अक्षरानुवाद, छायानुवाद, शब्दानुवाद, तथ्यानुवाद, एवं प्रकारेण अपि 4 गुणः अपि एतस्य भवति एव। अतः सम्यक् विकल्पः इति पश्यामः चेत् अधिकाधिकं 4 इति भवितुम् अर्हति, यतोहि अनुवादभेदः पश्यामः चेत् अक्षरानुगुणम् अनुवादः भवति, छायानुगुणम् अनुवादं भवति। छायानुवादम् इत्युक्ते तद् विषयं पठित्वा साक्षात् अनुवादं भवति। शब्दानुगुणं शब्दं दृष्ट्वा एव अनुवादं भवति, अथवा तथ्यं दृष्ट्वा केवलम् अनुवादं भवति। अतः 4 इति एव अधिकाधिकः एव शुद्धं भवति। मम पूर्ववीडियो मध्ये 3 इति उक्तवान्, किन्तु अनन्तरं यदा दृष्टवान् नैकेषु स्थानेषु 4 इति भवति। अतः 4 एव सम्यक् भवति। परवर्ती प्रश्नं प्रति गच्छामः, पश्यामः। NCERT इति संस्था कस्मिन् क्षेत्रे कार्यं करोति? पश्यामः चेत् तत्र सम्यक् विकल्पः भवति राष्ट्रीयशैक्षिक अनुसन्धानं प्रशिक्षणपरिषद् इति एतस्य संस्थायाः एव कार्यं करोति NCERT संस्था। अन्तिमं प्रश्नः अस्ति, अधिवक्ता परीक्षा मौखिकपरीक्षायाः मौखिकपरीक्षा नास्ति। एषा कीदृशी एका परीक्षा अस्ति? अत्र प्रश्नं करोति, अधिवक्ता या परीक्षा अस्ति सा एका मौखिकपरीक्षा न भवति, तस्मिन् स्थाने सा एका कीदृशी परीक्षा अस्ति इति प्रश्नं करोति एव। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। शलाकपरीक्षा, शास्त्रार्थपरीक्षा, साक्षात्कारः अथवा नीलपत्र परीक्षा कीदृशी परीक्षा अस्ति एतस्मिन् विषये अत्र प्रश्नं करोति। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अधिवक्ता परीक्षा कीदृशी भवति इति समीचीनम् उत्तरं यदि पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति। 4 विकल्पाः सन्ति एव। एषा एका मौखिकपरीक्षा नास्ति, तर्हि कीदृशी परीक्षा भवति? यदि मौखिकपरीक्षा नास्ति तर्हि कीदृशी परीक्षा अस्ति? एते परीक्षाणां विषये तु भवन्तः जानन्ति एव, यतोहि अन्यथा एकं परीक्षामूल्याङ्कनविषये स्वतन्त्र वीडियो आनयामः। सम्यक् उत्तरं भवति साक्षात्कारपरीक्षा। साक्षात्कारपरीक्षा भवति अधिवक्तानाम्, इत्युक्ते ये खलु वकील् भवति तेषां कृते या परीक्षा प्रचलति तादृशी परीक्षा भवति साक्षात्कारपरीक्षा। मित्राणि, एतदेव अद्यतनसत्रम् आसीत्, यत्र वयं चर्चितवन्तः केचन महत्त्वपूर्णप्रश्नानां विषये। अग्रिमसत्रे पुनः मिलामः, तावत्पर्यन्तं विरमामि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरम्। धन्यवादः, नमस्कारः।